विश्वानि देव सवितद्युतानि प्रासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् अस्तु यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मन्यः अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः वयं तावत् तत्र हम्म, अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य स्वर्गवर्गं पठन्तः स्मः अत्र अस्य अस्माकं क्रमे अष्टपञ्चाशः पाठः सप्तपञ्चाशः पाठः गतपाठः प्रवृत्तः तत्र यमराजस्य 14 नामानि पठ्यमानानि सन्ति तेषु कानिचन नामानि पठितानि धर्मराजः पितृपतिः समवर्ति परेतराट् कृतान्तो यमुनाभ्राता शमनो यमराड्यनः इति क्षणमेकमहं फलकं दर्शयामि फलकं दर्शयितुं कापि समस्या अष्टपञ्चाशत्तमः श्लोकः महोदय। आमां श्लोकः क्षणमेकम् कालः। आम्। पाठः सप्तपञ्चाशः श्लोकः अष्टपञ्चाशः च पठितः सम्यक् तत्र आम् इदानीम् अष्टपञ्चाशस्य पाठस्य आरम्भः भवति किञ्च ऊनषष्टितमस्य श्लोकस्य अर्धभागः पठ्यते तत्र अवशिष्टानि नामानि यमस्य पठ्यन्ते श्लोकार्धम् एवमस्ति तत्र कालो दण्डधर्षाद्ध देवो देवो वैवस्वतोऽन्तकः इति व्याख्यानं दर्शयामि आ, कालः इत्यपि तस्य नाम भवति आ, आ, कलयति आयुः इति तत्र उच्यमानमस्ति अत्र पश्यन्तु कलयति आयुः कलयति नाम गणयति गणनां करोति इति कलसङ्ख्याने पजाद्यजन्तात् नाम कलसङ्ख्याने इति धातुः अस्ति तथा नन्दिग्रहिपचादिभ्यर्यणिन्यचः इत्यनेन पचादि नाम अच् प्रत्ययः क्रियते किञ्च चुरादिस्थः एषः धातुः तस्वार्थे णिच् भवति तस्य णेर्णिट् इत्यनेन लुक् भवति कल इति जायते ततः प्रज्ञादिभ्यश्च इत्यनेन स्वार्थे अण् प्रत्ययः भवति इति मुकुटाचार्यः कश्चन कथयति अणि कल आदिवृद्धौ काल अकाल इति रूपं सिद्धं भवति इति कश्चन मुकुटाचार्यः कथयति तन्नास्ति इति एषः कथयति इति अ, कलेर्मित्वाभावात् नाम कलयति इति तत्र न सम्भवति यतोहि सः मित् नास्ति धातुः णिचि परतः तत्र उपधा ह्रस्वः भवति मितां ह्रस्वः इत्यनेन अतः कलह इति न भवति कालः इति भवेत् यदि
अणिजन्तात् अच् कृतः तर्हि अपि नाम प्रज्ञादिभ्यः अण् यः उच्यते सः स्वार्थे अस्ति, तस्य अपेक्षा नास्ति इति एषः कथयति। तदेव कथयति प्रज्ञाद्यणिरूपद्वयप्रसङ्गात्, नाम एषः स्वार्थप्रत्ययः यः अस्ति एषः विकल्पेन भवति। यथा प्रज्ञः एव प्राज्ञः इति तत्र उदाह्रियते प्रज्ञादिगणे पठितेभ्यः शब्देभ्यः एवम् उदाह्रियते प्रज्ञ एव प्राज्ञः इति। तर्हि एवमेव प्रकृतेपि कलह एव कालः इति स्वार्थे कालशब्दः भवेत् खलु। कालशब्दः स्वार्थे अणप्रत्यये यः अणप्रत्ययः यः क्रियते तदा काल इति शब्दः तु भवत्येव, परन्तु अणप्रत्ययस्य प्रकृतिभूतः यः कलशब्दः सोऽपि भवेदेव खलु। अतः कलः कालः इति रूपद्वयं स्यात्। अतः मुकुटेन यदुक्तं तन्नास्ति, तथा न वक्तव्यम्। एतेन स्वाम्यपि परास्तः, कश्चन स्वामी अस्ति व्याख्याता, सः अपि अत्र परास्तः भवति। मुकुटाचार्योऽपि परास्तः भवति, स्वामी अपि परास्तः भवति। एषः धातुः मित् नास्ति, अतः ह्रस्वः न भवति, अतः कलः इति रूपं न भवति, कालः इत्येव भवति इति भावः। तदेव अग्रे कथयति तस्मात् कालयति इति विग्रहः उचितः कालवर्णत्वाद्वा इति। हम्म। न काल इति विग्रह कालयति इति एव विग्रहः करणीयः, कलयति इति विग्रहः न करणीयः इति एषः वदति। हम्म। परन्तु कलयति इति बहुत्र प्रयोगः दृश्यते अपि, अतः अस्मिन् विषये घटादिगणः एकवारं सम्यक्तया पठनीयः। तत्र वस्तुतः कलधातुः नास्ति इति एषः वदति, अन्यत्र कलयति इति प्रयोगः बहुत्र उक्तः दृश्यते। अत्र महोदय पूर्वस्मिन् पृष्ठे बिन्दु अस्ति खलु आम्, तत्र तत्र मित्त्वाभावेपि नाम मित्त्वं नास्ति चेदपि अदन्तत्वादेव वृद्धेः अप्राप्त्या, नाम एषः धातुः अदन्तः अस्ति, वृद्धेः अप्राप्त्या कलयति इति मुकुटोक्तमेव समञ्जसम्। हा, एतत्तु व्याख्याता कथयन्नस्ति, तदेव मयापि एषः एव विषयः उत्थापितः यत् एषः व्याख्याता कः, भानुजिदीक्षितः, एषः अपि अत्र भ्रान्तः अस्ति, अत एव मया सह एव विषयः आरब्धः आसीत्। भवितुमर्हति, पश्यन्तु, मानवस्य बुद्धिः अस्ति एषः। मानवः कदापि परिपूर्णः न भवति, कदापि न। यः मैथुन्यां सृष्ट्यां मैथुन्या सृष्ट्या जन्म प्राप्तवान् अस्ति, सः कदापि परिपूर्णः न भवति, दोषाः सम्भवन्ति। तर्हि तत्र अस्माभिः स्वबुद्ध्या मेधया प्रज्ञया या यद् युक्तियुक्तम् अस्ति, परिष्कृतम् अस्ति, तत् ग्राह्यम्। तादृश्यै च मेधायै ईश्वरः अस्माभिः प्रार्थ्यते गायत्रीमन्त्रमाध्यमेन, तस्य सः एव अर्थः। अन्ये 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 मतावलम्बिनः मम कृते एतद् लभ्येत तल्लभ्येत जन्नत् लभ्येत तत्र एवं स्वर्गः लभ्येत इति अस्ति, परन्तु वयं वैदिकाः सनातनधर्मावलम्बिनः किमपि न याचामहे, किमपि न प्रार्थयामहे। वयं किं प्रार्थयामहे ईश्वरस्य सविधे, धियो यो नः प्रचोदयात्, अस्माकं बुद्धिः सद्विवेकिनी भवेत् इति। अतः एतादृशविषयेषु अपि सदसद्विवेकं कृत्वा यद् युक्तियुक्तं परिष्कृतमस्ति तद् ग्राह्यम्। अतः एतद् नाम ग्रन्थस्य सम्पादकः एतत् सम्यक् एव उक्तवान् अस्ति, नाम मित्त्वं नास्ति चेदपि, अस्तु मित्त्वं न स्वीक्रियते चेदपि, तर्हि कलसङ्ख्यान इति धातुः चुरादिषु अदन्तः अस्ति, तस्य लोपः भवति तत्र स्थानिवद्भावेन, सः अकारः वृद्धौ बाधकः भवति, यः अतौपधायाः इत्यनेन प्राप्यते वृद्धिः या। अतः वृद्धेः प्राप्त्या कलयति इति मुकुटोक्तमेव समञ्जसम्, अतः मुकुटेन यदुक्तम् अस्ति तदेव अत्र सम्यक् अस्ति इति एषः व्याख्याता कथयन् अस्ति। अतः तत्र जयदेवगीतेषु बहुत्र कलयति इति प्रयोगः मया श्रुतः वर्तते। जयदेवः अत्यन्तं प्रसिद्धः, विश्वप्रसिद्धः कविः। अहं तु तं कालिदासादपि ऊर्ध्वं चिन्तयामि, यतः यदा तं पठामि तदा
कस्मिन् लोके गम्यते अस्माभिः इत्येव न ज्ञायते। तस्य काव्येषु अपि कलयति इति प्रयोगः पर्याप्तः लक्षितः अस्ति। भानुं निरीक्षितमहोदय अत्र कथं भ्रान्तः इति भवितुमर्हति, चिन्ता नास्ति। अस्तु इत्यादि। महोदय, जयदेव अष्टपदी सः एव लिखितवान् आम् किल? आम् आम् आम्। कृष्णस्य, अस्तु अस्तु। कृष्णस्यापि अपि बहुविधानि गीतानि। एवं वा? राधिका कृष्ण तव विरहे, माधव हम्म, इत्यादि। अपि सत्यं च सत्यं। भवतां तत्र आन्ध्रदेशस्य चलनचित्रेषु तस्य बहूनि गीतानि यथावत् स्वीक्रियन्ते। एवं वा? प्रिये अस्तु। चारुशीले। ओ ओ एवं। अस्ति खलु एकं गीतम्। आम् आम् महोदय, अस्ति। सपदि अस्ति। मदनानलो दहति मम मानसम्। नाम बहु सः जयदेवः अत्यन्तं विलक्षणः अस्ति, भवतु नाम। हा, तर्हि हा, भवताम् आन्ध्रदेशस्य एकं चलनचित्रं दृष्टवान् अस्मि। आन्ध्रभाषाम् अहम् अवगच्छामि, यद्यपि वक्तुं न शक्नोमि। मेघसन्देशम् इति एकं हम्म, चलनचित्रमस्ति आम् आम् प्राचीनेषु। आम् आम्। तत्र जयदेवस्य पद्यानि प्रकामं विलसन्ति। अपि च तत् चलनचित्रं पुनः पुनः पश्यामः इति मनः भवति। परन्तु तद् मादृशाः गृहस्थिनः रसिकाः कदाचित् पश्यन्ति। यद्यपि योगिनाम् अथवा विरक्तानां सः विषयः न भवति। परन्तु काव्यसंसारः तथा भवति। यदि वयं कवेः हृदये प्रविश्य काव्यं पठामः, वस्तुतः नवरसैः आप्लाविताः भवामः। भवतु नाम, सः विषयः अत्र आनुषङ्गिकः, मुख्यः विषयस्तु अत्र अन्यः एव। अस्तु तर्हि, एवं व्याख्याता अत्र खण्डनं कृतवान्, परन्तु खण्डने एतदेव मित्त्वम्। अस्तु, मित्त्वं नास्ति चेदपि अदन्तः तु एष धातुः अस्ति एव। अतः प्रकृते उपधावृद्धिः न स्यात् खलु इति अस्ति। कालवर्णत्वाद्वा इति कथयति एषः। अन्यदपि हेतुं तत्र कथयति। नाम कालशब्दः वर्णवाचकः अपि अस्ति, कृष्णवर्णवाचकः कालशब्दः अपि भवति। अतः सः यमराजः कृष्णवर्णीयः अपि अस्ति। अतः एवं वा तत्र अस्माभिः कालयति इति विग्रहः करणीयः इति एषः कथयति। परन्तु एषः अपि तत्र प्रयोगं दर्शयति। अस्तु, प्रयोगं दर्शयति चेदपि तत् प्रकारान्तरेण सिद्ध्यति खलु। यथा मुकुटेन उपायः उक्तः अस्ति। नाम कलह इव कालः इति प्रज्ञादिभ्यः इत्यनेन अणिसति काल इति शब्दः वक्तुं शक्यते खलु। अतः अस्मिन् सन्दर्भे एकवारं कोशान्तरमपि पश्यामः। यथा तत्र कल्पद्रुमे द्रुमकारः कथं व्युत्पत्तिं कथयति तत् पश्यामः। पश्यन्तु, कल्पद्रुमकालः कारः अपि कथयति तत्र कलयति आयुः। सः अपि तथैव स्वीकृतवान् अस्ति। कलसङ्ख्याने पचाद्य च ततः प्रज्ञाद्यण, पश्यन्तु, तेन अपि तथैव स्वीकृतम् अस्ति। शब्दकल्पद्रुमकारः मुकुटात् प्राक्तनः। अतः सम्यगेव तेन उक्तम् अस्ति। भानुजीदीक्षितमहोदय अत्र भ्रान्तः अस्ति इति भासते। भवतु नाम। तर्हि प्रकृते एतत् यत् प्रामाण्यं तेन दत्तम् अस्ति, एकमस्ति खलु, कालो मृत्यौ महाकाले समये यमकृष्णयोः इति। क्षणमेकम्। एतत् मेदिनीकोशस्य उदाहरणमस्ति। मृत्युः इत्यर्थः अस्ति, महाकालः नाम शिवस्यापि नाम अस्ति, समयार्थे तु प्रसिद्धः अस्ति एव। यमार्थे पुनः अस्माकं कृष्णः यः अस्ति तस्यापि कालः इति नाम अस्ति। कंसादीनां चाणूराणि आदीनां सः अपि कालः भवति। अस्तु, यद्यपि परमात्मत्वदृष्टिः यदा कृष्णे स्थाप्यते तदा तु सर्वः अपि सः भवत्येव। अस्तु। ततः अग्रिमशब्दः अस्ति दण्डधरः। दण्डस्य महो- धरः। महोदय क्षम्यतां महोदय, अन्ततो गत्वा अत्र यः वृद्धि प्राप्नोति महोदय तदितेषु अचाम् आदेति सूत्रे। आमामां प्रज्ञादि तद् अणित् अस्ति खलु, तेन तद्धितेषु जानाति, तेन भवति। तत् कलह इत्यपि वक्तुं शक्यते। कालस्य नामान्तरं कलह इव कालः इति। हा, दण्डधरः, दण्डस्य धरः, षष्ठी तत्पुरुषः अस्ति। अथवा उपपदसमासोऽपि भवति। तथा चेत् दण्डधारः इत्यपि प्रयोगः भवति। तत्र हैमकोशे अस्ति, परन्तु आदौ एतत् पश्यन्तु, दण्डं धरति इति विग्रहे कर्मण्युपपदे अणिसति
दण्डधारः तत्र चौण्यणिति इत्यनेन वृद्धिः भवति यथा कर्म तद् अस्ति खलु कुम्भकारः इत्यादिषु दण्डधारः अपि भवति षष्ठी तत्पुरुषे दण्डधरः इत्यपि भवति दण्डधारो यमे राज्ञी इति हैमकोशे तत्र दण्डधार इति प्रयोगः विदृश्यते अमरकोशे तु दण्डधरः इत्येव अस्ति इति भावः महोदय षष्ठी तत्पुरुषसमासः कथं भवति? षष्ठी इति इति सूत्रं तावदेव न न न तत्र दण्डं धरति इति तु तत्र उपपदसमासः अस्ति किल? धरति इति धरः आदौ तत्र दण्डशब्दः सिद्ध्यति धरशब्दः पृथक् स्वीक्रियते तत्र हम्म। धृञ धारणा धारण धारणार्थकात् धातोः नन्दिगृहीपचादिभ्यो ल्युणिन्यचः इत्यनेन अचि गुणेरपरत्वे च कृते धर इति शब्दः सिद्धः भवति अतः दण्डस्य धरः दण्डधरः गङ्गायाः धरः गङ्गाधरः इति यथा तथा कौमुद्यामेषः विचारः कृदन्तप्रकरणे अस्माभिः पठितः अस्ति महोदय आम् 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 स्मृतवती अस्तु पश्यामि। तथा अस्ति आम्। ततः श्राद्धदेवः इत्युच्यते श्राद्धस्य देवः अंशभाक्त्वात् नाम श्राद्धस्य ये देवाः सन्ति तेषु एषः अपि एकः अस्ति अपि च श्राद्धस्य यः अंशविशेषः अस्ति श्राद्धकर्मणि यमाय अपि कश्चन अंशः स्थाप्यते तादृशम् अंशम् एषः भजते अतः एषः श्राद्धांशभाक् भवति इति कारणात् श्राद्धस्य देवः भवति पितृपतित्वाद्वा अस्माकं ये पितरः सन्ति दिवङ्गताः वर्तमाने विद्यमानाः वा वयं स्वयं वा तेषां सर्वेषामपि एषः पतिः भवति स्वामी भवति अतः श्राद्धदेवः इत्यपि एषः उच्यते इत्यस्ति ततः अ, अग्रिमं नाम भवति वैवस्वतः इति विवस्वतः अपत्यं विवस्वान् भवति सूर्यः अतः एषः यः यमः अस्ति सः पौराणिकादिप्रसङ्गानुसारेण तत्र सूर्यस्य पुत्रः भवति अतः विवस्वत् तत्र तकारान्तशब्दः भवति तस्मात् तस्यापत्यमित्यनेन अणि वैवस्वत् आदिवृद्धौ च वैवस्वतः इति प्रयोगः सिद्धः भवति इति अत्र विशेषः अग्रिमं नाम भवति अन्तकः इति अन्तं करोति अन्तयति तर्हि अत्र अन्तं करोति इत्यर्थे अ, अन्तयति इति नामधातुः सम्पाद्यते तत्र अन्त इति शब्दात् तत्करोति तदा चष्ट वार्तिकेन गणस्थं वार्तिकम् एतेन वार्तिकेन णिच् इति प्रत्ययः भवति तत्करोति इत्यर्थे अन्योऽपि अर्थः अस्ति तत्र तदा चष्टे परन्तु सः अर्थः भिन्नः तर्हि प्रकृते अन्त इति शब्दात् णिचि अन्त णिच् अन्त इ अन्त इत्यत्र तकारोत्तरवर्तिनः अकारस्य अधोलोपः इत्यनेन लोपः अन्त इ स्थानिकृतभावेन वृद्धिप्रसङ्गः नास्ति अपि च वृद्धिः तु एवमपि न भवति यतः अत्र उपधावर्णः नकारः अस्ति अतः अलोपानन्तरम् उपधावर्णः नकारः अस्ति अतः वृद्धिः तु नास्ति एव अन्ति इति ण्यन्तः धातुः सिद्धः भवति ततः विभक्तिकार्ये कृते अन्तयति क्षन्तव्यं तिङ्गुत्पत्तौ नाम लटिति पिशपि अन्तयति अन्तयतः अन्तयन्ति इत्यादीनि रूपाणि भवन्ति तर्हि यः अन्तयति सः अन्तकः भवति तर्हि अन्ति इति णिजन्तात् धातोः णुल् त्रिचौ इत्यनेन कर्तृर्थेन णुल् भवति तस्य अकादेशः भवति अन्त अका अन्तक णेर्णिटि इत्यनेन णेः लोपः अपि अवगन्तव्यः अन्तकः इति प्रयोगः सिद्धः भवति अतः सः अन्तकः अस्ति यमः अतः अस्माकं शरीरस्य अवसानं करोति चतुर्दश इमानि नामानि यमस्य पठितानि मन्यः इदानीं तत्र राक्षसानां नामानि आरभ्यन्ते महोदय तत्र क्षम्यतां महोदय अत्र यः निच् प्रयुक्तः स्वार्थे इत्यर्थे यतोहि अन्तं करोति इति विग्रहे तस्य नैव स्वार्थे नास्ति
तो तत्करोति। तर्हि तत्करोति इत्यर्थे अस्ति। इत्युक्ते मतलब अन्तं कार्यते इति अर्थः महोदय। कारयति न, करोति इत्येव अर्थे। तद्वार्तिक चौर्यं करोति तद्वत् वा? हा, तत्र तु शक्यते। चौर्यं करोति इति चौर्यशब्दात् यदि एतत् करोति तर्हि तु तत्र चोर्ययति इति रूपं भविष्यति। चौर्यशब्दात् णिच् भविष्यति। अतः तत् करोति इति अर्थे एव एषः णिच् अस्ति, स्वार्थे नास्ति। अन्यस्य अन्तं करोति इति वा? तदेव तदेव, करणक्रियायाम् एषः कर्ता, अन्तम् अत्र कर्म। वार्तिकम् एकवारं वदति वा महोदय? तत् तत् करोति करोति इति तदा तदा चष्टे चष्टे। इति अस्ति। हा, नाम तदा चष्टे नाम इत्युक्ते तत् क्रोधात्। तत् करोति, तच्छब्देन अत्र, तच्छब्दः सर्वनामशब्दः अस्ति। अतः तच्छब्देन सर्वेऽपि शब्दाः गृह्यन्ते। पाठं करोति, कोशं करोति, पाकं करोति, ध्वनिं करोति, किमपि वा करोति, सर्वेऽपि अत्र सुबन्ताः नामशब्दाः गृहीताः भवन्ति। विश्वं करोति, विश्वयति, क्रीडां करोति, क्रीडयति, पाकं करोति, पाकयति, अमरकोशं करोति, अमरकोशयति, एवं भवति। एवम् अन्तं करोति, अन्तयति। तदा चष्टे, आचष्टे नाम आख्याति, चक्षिणाख्याय, चक्षिण् व्यक्तायां वाचि, परन्तु तस्य प्रसङ्गः नास्ति अत्र। आचष्टे इति अन्योऽपि अर्थः अत्र अस्ति। यथा पाठम् आचष्टे, पाठम् आख्याति नाम समन्तात् कथयति, तर्हि तत्र पाठयति इति भविष्यति। एवं खलु अन्यः अवगम्यते? अस्तु इत्युक्ते महोदय स्वयं अ, अन्तं करोति न तु आमामाम्। कवचम् अन्यं प्रेरयति। प्रेरणार्थकः णिच् नास्ति एषः। अस्तु अस्तु अवगतं महोदय। राक्षसः राक्षसः कौणपः क्रव्यात्, क्रव्यादोऽस्रप आशरः, रात्रिञ्चरो रात्रिचरः, कर्बुरो निकषात्मजः, यातु धानः पुण्यजनो, नैरृतो यातु रक्षसी। पश्यन्तु तर्हि, पाकिस्तानजनानां कति नामानि अस्माभिः अधुना पठ्यन्ते। तेषु प्रथमं नाम अस्ति राक्षसः। केचन तादृशमनस्काः भारतेऽपि भवन्ति। पश्यन्तु, ते सर्वे एते यथा यथा व्युत्पत्तिं पठिष्यामः वयं, तथा तथा सर्वेपि गुणाः पाकिस्तानजनानां पुरतः आगमिष्यन्ति। वर्तमानपाकिस्तानजनाः, राक्षसः रक्षति अस्मात्। हम्म? नाम यः कोऽपि यस्मात् रक्षति, तर्हि यस्मात् रक्षति सः राक्षसः भवति इति भावः। तर्हि तत्र रक्षपालने इति धातोः, पालनं नाम रक्षणम्, रक्षणे इति धातोः णिजन्तं, णिजन्तात् ल्युडन्तं पालन इति रूपं भवति। तर्हि सर्वधातुभ्यः असुन् रक्ष अस् रक्षस्, रक्षः रक्षसि रक्षांसि, रक्षस शब्दः तु नपुंसकलिङ्गे, परन्तु रक्षस्, रक्षः एव राक्षसः इत्यर्थे। रक्षस् इति शब्दात् प्रज्ञादिभ्यश्च इत्यनेन स्वार्थे अणप्रत्ययः भवति। रक्षस् अण् आदिवृद्धिः, राक्षस राक्षस विभक्तिकार्ये कृते राक्षसः इति रूपं सिद्धं भवति। तर्हि अत्र एका जिज्ञासा उपस्थाप्यते। रक्षस् इति शब्दः तु नपुंसकलिङ्गे भवति खलु। नाम स्वार्थे यः अणविहितः, तस्य स्वार्थिकस्य अणः
या प्रकृतिः अस्ति रक्षस् इति, तस्याः लिङ्गं तु नपुंसकलिङ्गम् अस्ति। तर्हि प्रकृतेः नपुंसकलिङ्गम् अस्ति, तर्हि तस्मात् विहितस्य प्रत्ययस्यापि नपुंसकलिङ्गता एव खलु स्यात्। राक्षसं राक्षसे राक्षसानि इति भवेत्, परन्तु तथा न भवति। राक्षसशब्दः तु पुल्लिङ्गे दृश्यते। सामान्यतया स्वार्थप्रत्ययः यस्याः प्रकृतेः विहितः भवन्ति, तत्प्रकृतेः यल्लिङ्गं तदेव लिङ्गं भजन्ते। परन्तु तत्र काचित् परिभाषा अस्ति। स्वार्थिकाः प्रकृतितः, नाम स्वार्थप्रत्ययाः ये सन्ति, तेषां या प्रकृतिः अस्ति तस्याः प्रकृतेः अपेक्षया लिङ्गवचनानि अतिवर्तन्ते अपि। नाम ते स्वार्थप्रत्ययाः लिङ्गम् अतिक्राम्यापि तिष्ठन्ति, वचनमपि अतिक्राम्य तिष्ठन्ति। कदाचित् प्रकृतिः नित्य एकवचनान्त अस्ति, नित्यद्विवचनान्त नित्यबहुवचनान्त वा यदि अस्ति, तर्हि स्वार्थप्रत्यययोजनेन कदाचित् वचनान्तरमपि गच्छति। प्रकृतेः यल्लिङ्गम् अस्ति, कदाचित् तल्लिङ्गम् अतिक्राम्य अतिक्रमणं कृत्वा तस्य लिङ्गस्यापि भिन्नं लिङ्गमपि गृह्णन्ति स्वार्थिकाः। अपि शब्दग्रहणेन तेषां प्रकृतेः यल्लिङ्गं यद्वचनमस्ति तत्तु भवत्येव, परन्तु क्वचित् लक्ष्यानुरोधेन तथापि भवति इति परिभाषया उच्यते। अतः इति पुंस्त्वम्, अतः प्रयोगानुसारेण प्रकृते रक्षस् इति प्रकृतेः नपुंसकलिङ्गं विहाय पुल्लिङ्गतां गृह्णाति राक्षसशब्दः इति भावः इति अत्र अवगन्तव्यम्। एवं खलु इति अत्र विशेषः। महोदय, परन्तु रक्षते धातु नपुंसकलिङ्गे कथं वक्तव्यम्? धातुः न, शब्द। रक्षधातोः असुन् प्रत्ययः यदा कृतः तस्य अस् अवशिष्यते। ओह, रक्ष ओके। अस् रक्षस्, यथा हाँ। मन अस् मनस्, हम्म। मनः मनसि मनांसि, रक्षः रक्षसि रक्षांसि, तत्तु नपुंसकलिङ्गे एव अस्ति। ओ, असुन् प्रत्यय विहितः अस्ति वा? हा। अस्तु अस्तु। महोदय रक्षति अस्मात् इति को अर्थः महोदय, पुनः एकवारं वदतु। नाम अस्मात् एस्तों रक्षति बचांदा कोई, अतः यस्मात् रक्षति अथवा अस्मात् रक्षति तादृशः एषः रक्षः अथवा राक्षसः। यः रक्षति सः न राक्षसः। तो यस्मात् रक्ष्यते इति अत्र भावः। तर्हि अस्माकं रक्षा कस्मात् क्रियते? राक्षसात् क्रियते। कैः क्रियते? देवैः क्रियते। अतः प्रकृते यः असुन् अस्ति, सः असुन् अपादानार्थकः ग्राह्यः, कर्तृर्थकः न ग्राह्यः। बहुलम्, उणादयो बहुलं, बहुलग्रहणसामर्थ्यात् अथवा कृतो बहुलम्। उणादिप्रत्ययाः अपि कृत्प्रत्ययाः भवन्ति खलु। कृत्प्रत्ययाः अपि बहुलं प्रवर्तन्ते, यद्यपि कृतां प्रसिद्धः अर्थः कर्ता। अतः एष असुन् अपादानार्थकः ग्राह्यः, नाम यस्मात् रक्षां करोति यः कोऽपि, तर्हि यस्मात् रक्ष्यते, रक्ष्यामहे वयं, सः आक्रान्तः राक्षसः इति भावः। स्पष्टम्? स्पष्टं महोदय। हम्म। राक्षसो यातु धाने स्यात् चण्डायां राक्षसी स्मृता इति। यातु धान नाम राक्षसः एव पठिष्यते अग्रे। चण्डा, चण्डा नाम तदेव, यथा पूतना, ताडका, सुरसा इत्यादयः चण्डक्रियावत्यः, तासु ताः राक्षस्य। अस्तु, कौणपः इति अस्ति अग्रिमः शब्दः। कुणपं शवम्, कुणपः नाम शवः। भक्षयितुं शीलम् अस्य, यस्य स्वभावः शवं भक्षयितुम् अस्ति,
सः कौणपः भवति शीलम् इति अणप्रत्ययः भवति तच्छीलार्थकः एकक्षणम् आम् कुण कुणपम् इत्युक्ते शवम् इति अस्ति वा महोदय? कुणपः नाम शवः ओ इति एवं वा? पश्यन्तु ये केऽपि मांसाहारिणः सन्ति ते सर्वेपि कुणपाः नाम शवं भुञ्जते यतः जीवितं जीवितावस्थायां तु कोऽपि न खादति खलु अतः ते राक्षसाः एवं खलु। यदि एवं वदामः चेत् तावन्ति। धावन्ति न अस्मानेव तत्र खादन्ति अस्माकं हननं कृत्वा हा, परन्तु अस्तु ते अस्मान् वदन्ति भो भवन्तः अपि हननं कृत्वा एव खादन्ति खलु शाकानि तत्र अग्रिमः विषयः अस्ति विषयः नाम तत्र पीडा नास्ति महोदय, अधिका तदे पीडा तदे नास्ति। न्यायशास्त्रानुसारम् अथर्ववेदस्य च वनस्पतिविज्ञानानुसारं तृणेषु वनस्पतिषु च पीडानुभवः न भवति भवति चेदपि ते तत् सुखेन विना क्लेशेन सोढुं पारयन्ति तत्र प्रत्यक्षं प्रमाणमिदमेव भवति यतः तेषु तावताम् इन्द्रियाणाम् अभावः भवति यथा इन्द्रियाणि संवेदनयुक्तानि पीडां सहन्ते अथवा अनुभवन्ति मानवाः मानवानाम् इन्द्रियाणि तथा तेषां न भवति अतः यत्र पीडा नास्ति तत्र हिंसा न भवति यस्मिन् आहारे हिंसा न भवति तादृशः आहारः सात्विकः इत्युच्यते अतः मांसं न भक्षणीयं वा इत्यपेक्षया विषयः अस्ति यत् आहारः सात्विकः स्वीकरणीयः सात्विकः आहारः स एव यत्र हिंसा न भवति मांसाहारे हिंसा अस्ति यतः यं कमपि प्राणिनं वयं तत्र मारयामः तदा तस्य पीडा भवति सा हिंसा अस्ति इति तत्र अस्मदीयस्तर्कः भवति परन्तु ते मूर्खाः नावगच्छन्ति यतोहि तेषां मते स एव धर्मः अथवा तादृशः सामान्यः विषयः यथा इदानीं बहवः मानवाः मानवस्यैव गर्भमपि खादन्ति तथापि सन्ति कुणपाः औणपाः लोके अस्तु तं विषयं बहु न गच्छामि हा नाम तादृशानां मते तदपि न्याय्यम् अस्ति भवतु तर्हि कुणपशब्दात् अणिसति कौणपः इति सिद्धं भवति अन्योऽपि अस्ति कोणं पाति कोण इति उपपदे पारक्षण इति धातोः आतोऽनुपसर्गकः इत्यनेन कप् प्रत्ययो भवति हा तर्हि हम्म, कोणपस्य कोणपशब्दः सिद्धः अस्ति खलु कोणपस्य निर्ऋतेः अयम् नाम निर्ऋतिः काचित् दिक् अस्ति तस्मिन् दिशि एते राक्षसाः भवन्ति अतः ततः उत्पन्नाः भवन्ति निर्ऋत्यर्थे कोणपशब्दः साधितः कथं साधितः अस्मिन् विग्रहे साधितः कोणं पाति कोणं पाति नाम काचित् दिक् काचित् दिशा यस्याः निर्ऋतिः इत्यपि नाम अस्ति कोणपः इत्यपि नाम अस्ति नैऋति इति राक्षसः अस्ति किल, नैऋति दिक् अस्ति किल महोदय, तदपि अस्ति वा हा हा अत्र? तदेव तदेव अतः तादृश नैर्ऋतेः अयम् अस्ति कः अयं राक्षसः ततः उत्पन्नः वा अथवा तत्र भवः वा परन्तु एषः तु तस्येदं नाम तत्सम्बद्धः अस्ति एषः अतः कौणपः एवमपि व्युत्पत्तिप्रकारः व्युत्पत्तिभेदः अत्र उक्तः अस्ति हम्म महोदय महोदय क्षम्यतां महोदय शीलम् इति यत् सूत्रमस्ति महोदय तत्र मन्ये महोदय ठक् प्रत्ययः अस्ति अत्र महोदय कश्चन अन्य सूत्रेण कृतम् शीलं 4461 पश्यामः
शीलम् कस्य अनुवृत्तिः अस्ति तदस्य तावदेव खलु ठक् प्रत्ययः हा तर्हि तु काशिकाकारः अपि तदस्य ठक् प्रत्ययो भवति अस्तु उत्सर्गः अत्र ठक् एव अस्ति अपूपभक्षणं 414461 एषापि तदेव कथयति वा हा तर्हि तु चिन्तनीयम् तर्हि तु चिन्तनीयम् ऊणपं भक्षयितुं शीलमस्ति पुनः भक्षणार्थः अपि एतेन स्वीकृतः खलु इतना लंबा चौड़ा अर्थ कैसे ले लिया कल्पद्रुमकारं पश्यामः सः कथं कौणपशब्दस्य व्युत्पत्तिः प्रश्नः कः महोदय? प्रश्नः अयमेव यत् शीलमित्यनेन सूत्रेण तु ठक् विधीयते कथम् अण् इति एवम्, अस्तु अस्तु। कल्पद्रुमकारः कथयति कुणपस्त्रिधातुकं शरीरं शवो वा तं भक्षयितुं शीलमस्य इत्यणु एष अपि शीलार्थे अण् इति प्रत्ययं कथयति परन्तु सूत्रं न कथयति तच्छीलार्थे अण् केन कर्तुं शक्यते तच्छीलार्थकः अण् चिन्तनीयः तर्हि तु अतः तत्र उत्सर्गः ठकः उत्सर्गः अस्ति तत्र अष्टाध्याय्यां तु यः एतेन अत्र उपपादितः तत्र व्याख्यानम् एकवारं पश्यामः वा न्यासकारः महोदय, केवलं तत्र भक्षणार्थे एव ठक् भवति इति उक्तम् अष्टाध्यायी। हा परन्तु ठक् उक्तम् अण् अपेक्षितः खलु ओ अस्तु अस्तु, अवगतम्। तर्हि प्रकारान्तरेण वा वक्तव्यम् यद्यपि तच्छीलार्थे अस्माभिः तत्र एकम् इदाच्छीले क्रियों हेतुता अच्छीलेन रोमेषु सुप्रजातुर्निस्ताच्छीले एतेषा तु णिनिः एषः तु कृतप्रत्ययः अत्र तु एतेन तद्धितः अणकृतः अस्ति अतः न दृश्यते शीलार्थे अण न दृश्यते इत्येव अहं चिन्तयामि तर्हि तादृशः अर्थः अपेक्षितः एव इति यदि तर्हि तच्छीलार्थकः अण कथं बहुलं किमपि कुतश्चित् लभ्येत वा तद्धितप्रत्ययाः अपि बहुलं प्रवर्तन्ते इति कुतश्चित् लभ्येत वा चिन्तनीयं मान्याः अस्मिन् विषये न स्फुर्यते समाधानम् एतत्तु स्पष्टं यत् शीलमित्यनेन अण् तु न सम्भवति ठगेव सम्भवति यतः सः तत् क्षेत्रं तद्धितेषु ठकः क्षेत्रम् अस्ति तत्र उत्सर्गः ठक् अस्ति तत्र किमपि वार्तिकादिकमपि न दृश्यते शीलम् एकवारं तत्रत्यानि अन्यानि सूत्राणि छत्रादिभ्योऽणः एकक्षणम् एकक्षणम् अस्य शतकोटिदरिद्राणाम् अनन्तकोट्युपायः तिष्ठन्तु
छत्र इत्येवमादिभ्यः प्रातिपदिकः प्रत्ययः भवति तदस्य शीलमिति विषये ठकोपवादः छत्रं शीलमस्य इति छात्रः। अतः यद्यपि अत्र एषः शब्दः नास्ति, कः, कोणपशब्दः यद्यपि नास्ति, तथापि कथञ्चित् दोषेण लिखितं वा प्रायः महोदय? न, तत्तु दोषः तु अस्ति एव। महोदय कथं? आम्, 5214 पश्यतु। सूत्रं वदतु किमस्ति। तच्छील तद्धर्म तत्साधु। तत्साधुकारी, तत्तु प्रायः कृत् प्रत्ययः अस्ति। दृष्टः मया, एषः अपि दृष्टः, एषः कृत् प्रत्ययः अस्ति। प्रत्ययः अत्र प्रसङ्गः चलति कृत् प्रत्ययः धातोः एव भवन्ति। एषः तृतीयाध्यायप्रसङ्गः। तृतीयाध्यायः नाम कृत्, कृदध्याय एव। ते पञ्चम प्रत्ययाः अध्याये अस्ति खलु? किमस्ति सूत्रं वदतु आरम्भात्। एकनिमिषम्। अस्तु, यदा ओ, लब्धं भवति सूचय। अस्तु। अतः अहं किं चिन्तयामि, छत्रादिगणः अस्ति खलु, तत् अस्य शीलं, परन्तु तेनापि पूर्णतः अर्थः न लभ्यते। किम्? तदा तु अर्थः एवम् आगच्छेत् यथा अत्र कथम् उदाहरणानि पश्यतु। छत्रं शीलम् अस्य इति छात्रः, तर्हि तत्र विग्रहः कथं करणीयः? कुणपः शीलम् अस्य इति कौणपः, तर्हि कुणपः तस्य शीलं कथं भवेत्? तर्हि तत्र लक्षणः आश्रयणीयः अथवा प्रसङ्गाध्याहारः करणीयः। शवः राक्षसस्य शीलम् अस्ति, कस्मिन् विषये? भक्षणविषये। अतः भक्षणार्थः तत्र लक्षणया ग्राह्यः इति कथञ्चित् अणप्रत्ययेन साधनीयम्। अन्यथा तत्र शीलमित्यनेन तु औत्सर्गिकः ठगेव तत्र भवति। शक्ति तत्र अत्र ठकः अत्र एतद् ठग उत्सर्गः अत्र प्रवर्तते। प्राग्वहते ष्ठक् इति किमपि स्यात्, सूत्रमस्ति। अत्र पश्यन्तु, प्राग्वहते ष्ठक् तद्वहति रथयुगप्रासङ्गं वहति। यत्र वहति आगच्छति ततः पूर्वं पूर्वं ठगधिक्रियते इति तस्य अर्थः। अतः एतत् क्षेत्रं ठकः क्षेत्रम्, उत्सर्गः एषः, अपवादः मध्ये मध्ये सन्ति, यथा ण इति अस्ति। अतः प्रकृते छत्रादिभ्यो णः इत्यनेन णः तच्छीलार्थकः साधनीयः, तत्रापि लक्षणया निर्वाहः इति अहं चिन्तयामि। अत एव शब्दकल्पद्रुमकारः सूत्रं न तत्र दत्तवान्, परन्तु इत्यण अण् इति उक्तवान्, तद्दोषाय इति अहं चिन्तयामि। इति अण् इति कथयति, तत् कथम्? इतः पूर्वं पश्यन्तु, अण् कुत्रचित् दृश्यते वा? यद् योगविभागं वा कुर्मः अथवा तादृशम् अर्थं वा कुर्मः, इतः पूर्वम् अहं तु अणं कुत्रापि न पश्यामि। पश्यन्तु, सूत्रां नास्ति अस्मिन् ठगधिकारे। अतः अलम् एतेन चिन्तनेन यद् मया उक्तं सद्यः तदेव प्रमाणम्। अन्यथा अग्रे भवन्तः चिन्तनं कुर्वन्तु। अस्तु। तर्हि सूत्रं दोषेण उक्तं किल महोदय? तत्तु अस्ति वा? तत्तु सुप्यजातौ तदेव भवति वा? न न ताच्छील्यात्? नैव नैव, सः तु णिनिः। हा, परन्तु अत्र अण् केन सूत्रेण अण् भवति? नास्ति एव, ण इति छत्रादिभ्यो णः इति। तत्रापि ओ, छत्रादिगणः आकृतिगणः स्वीकरणीयः अस्तु अस्तु, कथञ्चित्। एवं वा? अस्तु अपि अस्तु। च शीलार्थः तत्र आगच्छत्येव। अपि लक्षणया तत्र अर्थनिर्वाहः करणीयः इति, बहु किमपि अत्र करणीयं स्यात्। अथवा अन्या व्युत्पत्तिः अस्ति, यदि एषा न स्वीकरणीया, कोणपस्य तत्र इदं तस्य इदम् इत्यादिकम् इत्यपि व्युत्पत्तिः उक्ता खलु। परन्तु तदेव भानुजीदीक्षितः एव, भानुदीक्षितो वा भवतु, तस्य पिता वा भवतु, दोषाः सर्वत्र ग्रन्थेषु भवन्त्येव।
भानजीदीक्षितस्य पिता भट्टोजीदीक्षितः। अस्तु, अग्रिमः शब्दः, अग्रिमशब्दः तत्र अस्ति प्रव्यात् क्रव्यात्। क्रव्यम्, आममांसम्। आमः नाम अपक्वम्, कच्चा मांस। आममांसम् अत्ति। एतादृशाः क्रव्यादः मया केरळेषु दृष्टाः। ते केरळेषु कतिचन क्रव्यादः आमं मांसं भुञ्जते पिशाचिनः। अस्तु, तर्हि तत्र क्रव्य इति उपपदे, कर्मण्युपपदे अधभक्षणे इति धातोः विट् इति प्रत्ययः भवति क्रव्ये च इत्यनेन। अतः विटः सर्वलोपः भवति। क्रव्य अत् सवर्णदीर्घः, क्रव्याद् विभक्तिकार्ये कृते क्रव्यात् इति रूपं सिद्धं भवति। सम्यक्। एषः हलन्तशब्दः क्रव्यात्। उपपदसमासः वा? हा, उपपदसमासः। अकारान्तोऽपि क्रव्याद इति शब्दोऽपि अस्ति। हम्म। हा, पश्यामः अग्रे किं किं वदन् अस्ति। अदोनन्ये इत्येव सिद्धे अण्। अदोनन्ये अनन्नार्थे नाम अन्नभिन्नार्थे इत्येव सिद्धे अणबाधनार्थमिदं नाम अदोनन्ये इत्यनेनैव यद्यपि विट् प्रत्ययः सिद्धः भवति तर्हि क्रव्ये च इति किमर्थम् इत्येतत् कर्मण्यण इत्यनेन यः अण् प्राप्तः भवति तस्य बाधनाय इति कौमुद्याम् अस्माभिः विस्तरेण पठितमस्ति, विस्तरेण तत्रैव चिन्तनीयम्। अस्तु, तेन आम मांसभक्षके क्रव्यादः इति न भवत्येव। हा, एषः अपि विचारः तत्र कौमुद्यां विस्तरेण चर्चितमस्ति। तत्रत्यं कापि पेस्ट् एव एषः कृतवान् अस्ति स्वपितुः ग्रन्थात्। पिताजी अपि काशिकातः कृतवान्, काशिकाकारः महाभाष्यात् कृतवान्। हा, नाम यः तु मांसं पक्वीकृत्य खादति सः क्रव्यादः। राक्षसाः तथैव अपि भवन्ति, परन्तु अपक्वं मांसं यदि खादन्ति तर्हि क्रव्यात्, पक्वं मांसं यदि खादन्ति तर्हि क्रव्यादः। क्रव्यादः, क्रव्यादौ, क्रव्यादाः, क्रव्यादाः रामशब्दोक्त इत्यस्ति। विस्तरेण कौमुद्याम् अत्र द्रष्टव्यम्। अग्रे किमस्ति तत्र? अस्रपः। एकक्षणं, न क्रव्यान् मांसाशिरक्षयो रक्षसोः, क्रव्यान् मांसाशिरक्षसोः इति हैमकोशे अपि अस्ति। क्रव्यात् मांसाशि, मांसम् अश्नाति इति मांसाशि, मांसाशि, मांसाशिनौ, मांसाशिनः, मांसाशिन् शब्दः। रक्षसः नाम एते अर्थाः पर्यायशब्दाः अन्यपि दृश्यन्ते हैमकोशे इति भावः। महोदय अत्र कौ द्वौ शब्दौ महोदय एकं मांसशिर क्रव्यात् मांसाशी, मांसाशिन् शब्दः सुपजातोणिनिस्थात् चिल्यतेन णिनिः। पुनः रक्षसः, रक्षस शब्दः तदनेव साधितः। सम्यक्। अग्रिमः शब्दः भवति क्रव्यादः, अकारान्तः खलु। तद्विषये किं कथयति? कृतं, छिन्नं, कृत्तं। हा, कृत्तं, कृतिच्छेदने इति धातुः अस्ति ईदित्, तस्य कृतान्तं कृत्तम् अर्थात् छिन्नं। तदेव पुनः विशेषतः कृतं पक्वं च भुङ्क्ते इति क्रव्यादः। कथं कथं कथं? हा हा, अस्तु अस्तु। कृत्तविकृतपक्वशब्दस्य पृषोदरादित्वात् क्रव्यादेशः। कृत् इति शब्दस्य क्रव्य इति आदेशः पृषोदरादीनि यथोपदिष्टम् इत्यनेन भवति इति भावः। कृतं छिन्नं तदेव पुनः विशेषितः कृतं पक्वं च भुङ्क्ते।
नाम कृतं छिन्नम् इत्यस्य कृतं पक्वम् इत्यर्थः स्वीक्रियते। कृतं नाम सम्यक्तया छिन्नभिन्नादिकं पाकक्रियया तत्र छिन्नता जायते खलु, अतः तदेव अत्र उच्यते। परन्तु कृत्तशब्दस्य स्थाने क्रव्य इति आदेशः कृत् कृत्तम् अस्ति अथवा विकृतम् अस्ति अथवा पक्वम् अस्ति इत्यादीनां सर्वेषाम् अपि शब्दानां स्थाने क्रव्य इति आदेशः प्रचोदनादिगणसामर्थ्यात् भवति। प्रचोदनादीनि यथोपदिष्टम् इति सूत्रमस्ति इति काशिकाकारः कथयति। अस्तु, शब्दार्णवे कृदध्याये, शब्दार्णवः कश्चन कोशः, सदान्नादकणादौ च स्यात् क्रव्य स्यात् क्रव्यात् आममांसभुक् इति तत्र उक्तं वर्तते। क्रव्यादः कृत्त विकृतपक्वमांसभुच्यते इति। तत्र सदात् सदा अन्नात् अन्नादकणादौ द्विवचनम् अस्ति। सदान्नाद कणादौ कथं विग्रहः अत्र करणीयः? च न न, प्रायः शब्दद्वयमस्ति अत्र, शब्दत्रयमस्ति। अन्नादकणादौ, अन्नादश्च कणादश्च, अन्नादकणादौ तर्हि सद इति अकारान्तशब्दः स्वीकरणीयः स्यात् वा? सद अन्नाद, सदान्नाद, अथवा सदा, अच्छा अच्छा सदा, सदा इति भिन्नम् अव्ययम् गन्तव्यः। सदा सदा नाम सर्वदा, सर्वदा अन्नादकणादौ च स्यात् क्रव्य, नाम एतत् कदाचित् कोशे भिन्न गतश्लोकेन सह अपि सम्बन्धः स्यात्। अतः अत्र अस्ति विषयः, स्यात् क्रव्यात् आममांसभुक्। नाम क्रव्यात् कः भवति? यः कच्चा मांस खादति। आमः नाम अपक्वः, सः क्रव्यात् भवति। क्रव्यादः अकारान्तः यः क्रव्याद इति शब्दः अस्ति, कृतविकृतपक्वमांसभुक् नाम कृत्तं मांसं विकृतं मांसं पक्वं च मांसं यः खादति सः क्रव्यादः भवति इति अत्र विशेषः। समयः कः जातः? अस्तु, झटिति झटिति वदामि, ततः रिकार्डिङ्ग् शृण्वन्तु, प्रश्नाः चेत् अग्रिमपाठे स्वीकरिष्यन्ते। हा, उभयोः सामान्येन प्रयोगः न, तस्माद् योगार्थस्य व्यवस्थितत्वेऽपि गौण्या, नाम गौण्या वृत्त्या इति भावः, गौणी काचित् वृत्तिः भवति खलु। उभयोः सामान्येन प्रयोगः नाम क्रव्यात् क्रव्याद इत्यनयोः द्वयोः अपि योगार्थस्य, नाम योगेन सम्पन्नयोः, सूत्रेण सम्पन्नयोः अनयोः शब्दयोः यद्यपि व्यवस्था अस्ति तथापि गौण्या उभयोः सामान्येन प्रयोगः, नाम द्वयोः अपि राक्षसार्थं प्रयोगः भवति। यद्यपि क्रव्यात् इति यः, अत्र भावं वदामि, क्रव्यात् इति यः अपक्वमांसं खादति सः क्रव्यात्, यः पक्वमांसं खादति सः क्रव्याद। तर्हि यः पक्वमांसं खादति सः राक्षसः न इति न, सः अपि राक्षसः। यः अपक्वमांसं खादति सः राक्षसः न इति न, सः अपि राक्षसः। द्वयोः कृते सामान्येन नाम राक्षसस्य कृते द्वयोः अपि शब्दयोः सामान्येन प्रयोगः भवति गौण्यावृत्त्या। गौणीवृत्तिः तत्र अलङ्कारग्रन्थेषु चर्च्यते, तत्र विस्तरेण नोच्यते, तत्र पश्यन्तु। अस्तु, हा, अस्रं कोऽर्थः? रक्तं पिबति, रक्तपानं करोति यः। आतोर्नुसर्गेकः इत्यनेन कः नाम अस्र इति उपपदे तत्र पादहतोः कप् प्रत्ययः भवति, अतः रक्तपः न अस्रपः, अस्रपः अस्रपः इति रूपं सिद्धं भवति। न तु टक् टक् न भवति, पिबते सुराशीध्वोः इति वचनात्। नाम तत्र एतेन वार्तिकेन पिब नाम पिब धातोः सुरार्थे अपि च शीध्वर्थे, शीधु नाम तदेव रक्तं वा अथवा एतादृशः अर्थः तत्र, शीधु नाम तदेव किमपि मधु वा इति अथवा मद्यं वा इति अर्थः अपि तस्य भवति। सुरा इत्यपि अर्थः शीधु इत्यस्य अपि भवति। अतः तादृशे अर्थे गम्यमाने एव टक् भवति, अतः अत्र टक् नास्ति इति भावः। तद्वार्तिकं पश्यन्तु रिक्तसमये। दन्त्यसवान्, दन्त्यसवान्, अच्छा,
दन्त्यः यः सकारः तद्वान् एषः शब्दः अस्ति। कः? अस्रपा। दन्त्यः यः सकारः तद्वान् एषः अस्रपशब्दः अस्ति। अस्रपाः तु जलौकायां डाकिन्यां राक्षसेतुना इति मेदिनीकोशे तस्य अन्ये अपि पर्यायशब्दाः उक्ताः सन्ति। जलौका, डाकिनी, राक्षसः, अस्रपाः। यथा विश्वपाः इति भवति खलु, तर्हि तत्र पा धातुः स्वीक्रियते खलु। विश्वपाः इति चेत् तर्हि क्विप् आश्रयणीयः। अकारान्तश्चेत् क प्रत्ययः आतोनुपसर्गे कः इत्यनेन उक्तः एव। अत्र एतमपि भेदं पश्यन्तु। अन्तिमशब्दः अस्ति श्लोके आशरः। न श्रपयति क्रव्यत्वात् अश्रपः पजाद्यच्। नाम श्रपधातोः अच् प्रत्ययः भवति। न श्रपयति नाम को अर्थः? श्रपधातुः कस्मिन् अर्थे? शापार्थे वा? क्रव्यात्वात् अश्रपः। एकक्षणं श्रपधातुं पश्यामः। श्रप श्रा इति तु महोदय समानः। आ? श्रप श्रा। श्रप् श्रप श्रापाके। श्रा। अच्छा, अत्र अथ पश्यतु महोदय, अथ निनि अच् प्रत्ययं कृत्वा णिजन्तः णिजन्तः प्रयोगः। न अच्छा न पचति। अच्छा अच्छा, अस्तु अस्तु। पाकं न करोति इति अथवा न कारयति इति। क्रव्यात्वात्। आम्, क्रव्यात् अस्ति खलु सः अपक्वं मांसं खादति। अथ न श्रपयति नाम पाकादिविषयः एव नास्ति तस्य। अथ अश्रपः अस्ति एषः। पचाद्यच् नाम तत्र नै उपपदे श्रपधातोः नन्दिकरिपचादिविणोनेन च इत्यनेन अचि सति अश्रपशब्दः सिद्धः भवति इति एषः कथयति। एवं खलु। तालव्यशवान् नाम अत्र श मध्ये तालव्ययः शकारः तद्वान् एषः अश्रपशब्दः अस्ति। ओहो हो, न न न न, एषः विचारः आशरशब्दविषये नास्ति। अस्रपः इति पूर्वं पठितं खलु, तत्र अश्रपः इत्यपि पाठः अस्ति। अतः एवं प्रकारान्तरेण अश्रपः शब्दः अपि भवति इति पाठभेदचर्चा एव। अस्तु। आश्रपशब्दविषये तु अधुना पश्यामः। आशरशब्दविषये तु अधुना पश्यामः। किमस्ति? श्रुहिंसायाम् आश्रणाति नाम आसमन्तात् सर्वस्मात् अपि भागात् हिंसां करोति यः। तर्हि आङ्गुपसर्गपूर्वकात् श्रु धातोः पचाद्यच् नाम नन्दिग्रहिपचादिभ्योरुणिन्यचैतन्येन अच् प्रत्ययः भवति, गुणादिकं भवति। आश्रपः इति शब्दः सिद्धः भवति। अग्रे किं कथयति? आशिरः इति पाठे अशेरणिच् इति किरच् प्रत्ययः भवति। तत्र श्रु धातुः स एव, किरचः इर अवशिष्यते, आशिरशब्दः अपि जायते। आशिरो धनुषः शङ्कुः क्रव्यादोस्रप आशर इति संसारावर्तः। तस्मिन् कोशे एवं पर्यायशब्दाः अपि अत्र उक्ताः सन्ति। आशिरोर्के रक्षसे अग्नौ इति अन्यत्रापि एते शब्दाः दृष्टाः भवन्ति। विचारयन्तु। इतः अग्रे पठिष्यामः। प्रश्नाश्चेत् अग्रिमे पाठे अथवा समूहे प्रश्नान् स्थापयन्तु। सत्यं मया गन्तव्यमस्ति। अद्य मम महाविद्यालये स्पोर्ट्स् मीट् अस्ति, अतः क्षन्तव्यः। अद्य प्रश्नान् स्वीकर्तुं न शक्नोमि। महोदय कक्षायाः विषये वदति इति उक्तवान्। हा, अस्तु, धन्यवादः। वदामि किञ्चित्। एकक्षणं फलकं दर्शयामि, विलम्बितः। प्रार्थनायन्त्रं दर्शयति वा महोदय? अस्तु तर्हि। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रियचामृताय च। एवं च अमरकोश इत्याख्यस्य ग्रन्थस्य अस्माकं क्रमे अष्टपञ्चाशः एषः पाठसम्पन्नतां गतः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।